मुख्य वक्ता मान्यः भरतजी बैरागी महोदयान् स्वविचारान् प्रकटयन्तु इति विज्ञापना। सर्वेभ्यः नमस्कारः। अद्यतन कार्यक्रमस्य मुख्य अतिथि मान्याः पाटीदार महोदयाः अस्मिन् शिबिरे ये पठितवन्तः सर्वे भ्राता भगिन्यश्च यत् अस्मिन् शिबिरे ये पठितवन्तः भवन्तः सर्वेपि संस्कृतेन संभाषणं कर्तुं प्रयासरताः सन्ति, संस्कृते भाष्यमाणाः सन्ति। एतत् महत् हर्षस्य विषयः। चेतन जी ध्वनि श्रूयते? आम् श्रूयते। आमां क्षम्यताम्। एतत् महत् हर्षस्य विषयः अस्ति यत् अस्मिन् समये वयं सर्वेपि संस्कृतेन सम्भाषणं कर्तुं प्रयत्नं कृतवन्तः, पठितवन्तः च। किन्तु मुख्यमध्ये एतदपि प्रश्नः अस्ति, वयं संस्कृतेन पठित्वा किं करिष्यामः? संस्कृतं किमर्थम् आवश्यकं? संस्कृतेन किं साधितुं शक्नुमः? संस्कृतस्य का उपयोगिता? बहूनां प्रश्नानां समूहः अस्माकं पुरतः भवति। किन्तु एतद् अस्माकं महत् सौभाग्यस्य अस्माकं सर्वेषामपि संस्कृतभारत्याः विषये किञ्चित् वदामि। संस्कृतभारती गत 41 वर्षेभ्यः संस्कृतं जनभाषा भवतु, संस्कृतेन पुनः संभाषणं जनाः कुर्युः, संस्कृत आधारित जीवनशैली पुनः अस्मिन् भारते भवतु, एतत् सर्वं विचिन्त्य कार्यं कुर्वती अस्ति। अद्य संपूर्ण भारते प्रत्येकस्मिन् प्रान्ते संस्कृत भारत्याः कार्यम् अस्ति। प्रायः 85% जिला केन्द्रेषु कार्यम् अस्ति संपूर्ण भारते। 631 जिला मध्ये संस्कृतस्य कार्यम् अस्ति। 24 देशेभ्यः संस्कृत भारत्याः कार्यम् अस्ति। पश्यन्तु, यदि वयं पश्यामः चेत् इदानीं महत् महामारी अस्ति संपूर्ण विश्वे, और संपूर्ण विश्वे महामारी अस्ति। एतेन अपि अस्माकं स्वीकार्यता संस्कृतस्य भारतीयाणां कीदृशी स्वीकार्यता समाजे अस्ति एतत् प्रतिपादितम् अस्ति। यथा इदानीं कृष्ण सुदामा द्वयोः संवादः मैत्री प्रदर्शितं बालकैः भगिन्यैः, महत् हर्षस्य विषयः। पश्यन्तु, अद्यतन इतिहासः वदति 2000 वर्ष पुरातनं, किन्तु अस्माकं इदानीमेव कृष्ण सुदामा इति एतत् नाटकं दृष्ट्वा एतत् सिद्धं भवति। 5100 वर्ष पूर्वं, 5125 या 23 वर्ष पूर्वं एषा घटना घटिता आसीत्। तदपि युधिष्ठिर युगाब्ध गणनानुसारेण। तो एतेन सिद्धं भवति कि भारतस्य कीदृशी परंपरा वैभवता आसीत्, तस्य प्रमुख कारणम् आसीत् संस्कृतम्। यदि वयं पश्यामः, जनाः वदन्ति भारते किमपि नास्ति, भारतीयः अनपढ़ अस्ति, भारतीयानां जीवने तु किमपि नास्ति। पश्यन्तु, कोरोना कालमध्ये एव योग आयुर्वेद द्वयोः उपयोगिता समाजे सिद्धम् अभवत्। द्वयोः कारणात् एव संपूर्ण भारते कीदृशी रक्षणं समाजस्य कृते जातम् अस्ति एतद् अस्माकं दृष्टिपथे अस्ति।
पुनः यदि वयं पश्यामः चेत् पश्यतु अस्माकं भारतीय समाजस्य पारिवारिक यद् व्यवस्था आसीत् तद् वयं पश्यामः चेत् अद्भुतम् आसीत्। एक समाज एक परिवारः रामायणस्य एव स्वीकुर्मः चेत् पितुः वचनकारणात् पुत्रः 14 वर्षपर्यन्तं वनं गतवान्, वने निवासं कृतवान्, कष्टान् सोढुत्वा महत् कष्टं स्वीकृत्य जीवनं व्यापितवान्। सः अस्ति परिवारः। एका पत्नी पतिनिमित्तं किं कर्तुं शक्नोति? सः राज्ञः पुत्री जीवने कदापि कण्टकारकेण मार्गः न दृष्टः तया सा वनं गत्वा सर्वमपि यद् यद् पति कृतवान् तत् सर्वमपि सापि तेन सह स्कन्दतः स्कन्दं योजित्वा तत् कार्यं कृतवती। एकः भ्राता कीदृशः? ज्येष्ठः भ्राता वनं गतवान्, सः राजपदं न प्राप्तवान्, सः तस्य पादरक्षां स्थाप्य प्रतीकरूपेण तस्य प्रतिनिधिरूपेण 14 वर्षेभ्यः शासनं कृतवान्। किम् एतत्? एतदेव भारतीय संस्कृतिः अस्ति, एतदेव अस्माकं जीवनम् अस्ति। अन्यस्य कृते त्यागस्य परंपरा केवल भारते अस्ति। वयं समाजस्य कृते जीवामः, एषा नीति भारते अस्ति। वयं राष्ट्रस्य कृते जीवामः, एतत् केवल भारते एव अस्ति। भारते अपि किमर्थम् अस्ति? तत्र संस्कृतम् अस्ति। यदि भारततः संस्कृतं निष्कासयामः चेत् इंडिया भवति। और वयं पश्यामः, पश्यन्तु, यदा आरभ्य मेघालय पद्धति आगता तदपि त्यजतु। 40, 40, 45, 50 वर्ष पूर्व पश्यामः चेत् भारतस्य दृश्यं भिन्नम् आसीत्। 30 वर्ष पूर्वं पश्यामः चेत् कान्वेंट शिक्षा न आसीत्, सर्वमपि एक समानमेव आसीत्। किन्तु इदानीं वयम् आङ्ग्लजनानां निर्माणं कुर्वन्तः स्म मानसिक रूपेण। वर्णेन तो वयं सर्वेपि भारतीयाः, किन्तु मस्तिष्क और मानसिक चिंतन आध्यात्मिक यद् अस्माकं चिन्तनम् अस्ति तदनुगुणं वयम् इदानीं भारतं न पश्यामः। तर्हि इदानीम् एतत् दायित्वम् अस्माकम् अस्ति, एतत् अस्माकं कन्धे अस्ति, और एषः संक्रमणकालः अपि अस्ति। पुनरपि भारतस्य उत्थानं जायमानम् अस्ति, पुनरपि सा संस्कृतमाता प्रत्येकस्य जनस्य मुखे आगन्तुम् उद्युक्ता अस्ति, किन्तु प्रयासः अस्माभिरेव करणीयम् अस्ति। अत्र 90 जनाः अस्मिन् समूहे संस्कृतं पठितवन्तः, भिन्न भिन्न प्रान्तस्य प्रतिनिधित्वं भवन्तः कृतवन्तः। किम् अद्य आरभ्य वयं सङ्कल्पं कर्तुं शक्नुमः? मम गृहे न्यूनातिन्यूनम् 1 घण्टात्मकं संस्कृत सम्भाषणं भविष्यति। यदहं पठितवती तस्य उपयोगं हम समाजस्य कृते वा मम परिवारस्य कृते करिष्यामि। मित्राणि, एतत् सर्वेषामपि दायित्वम् अस्ति। अस्माकं संस्कृत्याः रक्षणस्य मूल दायित्वम् अस्माकं सर्वेषाम् अस्ति, और अस्माकं हस्ते सहस्त्रम् अस्ति। किं? संस्कृतं। पश्यन्तु कीदृशं चिन्तनम् अस्माकं पूर्वजानाम् आसीत्। वसुधैव कुटुम्बकम्। अहं न, मम पुत्रः न, मम परिवारः न, मम वीथि न, मम ग्रामः न, मम नगरं न, मम प्रान्तः न, मम देशः न, सम्पूर्ण विश्वः मम परिवारः। एतत् चिन्तनं केवल भारते भवितुमर्हति, कुत्रापि अन्यत्र न भवितुमर्हति। भारतात् बहिः गच्छामः चेत् तत्र तु केवल समझौता अस्ति, भोगवादी संस्कृतिः अस्ति। पति पत्नी द्वयोः कृते किमपि तत्र परस्परः तथा तदेक अनुबन्धः अस्ति। और अस्माकं भारतीयानां मध्ये किमस्ति? 7 जन्मानां कृते तदस्ति, ततोपि अधिकः भवतु। पश्यतु, संस्कृते वियोगः नास्ति, विच्छेदः नास्ति। संस्कृते तो केवल समायोजनम् अस्ति, योगः अस्ति, योजनम् अस्ति। एतस्मात् कारणात् एव भारतस्य या संस्कृति इदानीं पर्यन्तं रक्षिता अस्ति, तस्य मूलमध्ये रीढ अस्ति, तदस्ति संस्कृतम्। और यदा आरभ्य संस्कृतं समाजतः या परिवारतः बहिर्गतः, पश्यन्तु इदानीं परिवारस्य अवधारणा परिवर्तिता अस्ति। पुत्रः एकः, पुत्री
मम अहम पत्नी चतुर्णां परिवारः भवति स्म 20-30 वर्षेभ्यः पूर्वम्। इदानीं तु सम्पूर्ण विकृति जायमाना अस्ति। ततः अपि पूर्वं पश्यामः चेत् 20-25-50 जनानां परिवारः भवति स्म, किन्तु इदानीं सर्वमपि नष्टप्रायः अस्ति। एतस्मिन् विषये अस्माकं चिन्तनम् आवश्यकम् अस्ति। किं वयं वसुधैव कुटुम्बस्य यद् चिन्तनं संस्कृति अस्ति तत् सिद्धं कर्तुं शक्नुमः किम्? आम्, कर्तुं शक्नुमः। किं भारतम् ऐक्यं कर्तुं शक्नुमः किम्? आम्, कर्तुं शक्नुमः। पश्यतु, अहम् इदानीम् एका भगिनी ततः कोलकातातः आसीत्, एका रांचीतः, मुम्बईतः, भिन्न भिन्न प्रान्तानां भिन्ना भिन्ना भाषा अस्ति, किन्तु संस्कृत कारणात् वयं सर्वे अपि एकीकृत्य परस्पर संवादम् आरब्धवन्तः। प्रायः भवन्तः 90 जनाः सन्ति। परस्पर इदानीं पर्यन्तं कस्यापि मुखदर्शनं साक्षात् न जातं स्यात्, साक्षात् कस्यापि परिचयः न स्यात्, किन्तु एतस्य संस्कृतस्य प्रभावं पश्यन्तु। एवं भाति मम भगिनी कोलकाता मध्ये अस्ति, मम एका भगिनी मुम्बै मध्ये अस्ति, मम एका भगिनी रांची मध्ये अस्ति, एका तत्र सेन्धवा मध्ये अस्ति। कीदृशः भावः निर्माणं जातम् अस्ति एतस्य पृष्ठे पश्यामः चेत् केवलं संस्कृतम् अस्ति। और संस्कृतम् एव अस्माकं रक्षणं करिष्यति, अस्माकं संस्कृत्याः रक्षणं करिष्यन्ति। अद्य भवतां वर्गस्य समापनं नास्ति, अद्य आरभ्य एतद् अस्माकं कृते आरम्भः अस्ति, अस्माकं दायित्वस्य वर्धनम् अस्ति। एतत् विचिन्त्य संस्कृतस्य कृते किं किं कर्तुं शक्नोमि एतस्मिन् विषये चिन्तनं करणीयं। किम् 1 घण्टा अहं न्यूनं वाट्साप् चालिष्यामि, किम् 1 घण्टा न्यूनं अहं ट्विटर उपरि समयं दास्यामि, चलिष्यति, किन्तु 1 घण्टा तो हम संस्कृत करते दास्यामि एव निश्चयेन। एतद् मम संकल्पः। और संकल्पः अपि कीदृशः? पितामह भीष्म तादृश संकल्पः। संकल्पः कीदृशः? विश्वामित्र तादृश संकल्पः। संकल्पः कीदृशः? रामस्य यथा संकल्पः आसीत् 14 वर्षेभ्यः वने वासः करणीयः चेत् करणीयः एव। अनन्तरं यदि कैकेयी अपि गता, कौसल्या अपि गता, वसिष्ठजी अपि गता, भरत अपि गतः, सर्वे अपि चित्रकूटे गत्वा उक्तवन्तः इदानीं भवतः तद् अभवत्, भवान् चलतु, सर्वं समापितवन्तः, भवान् अयोध्यां प्रविशं कृत्वा तत्रत्य राज्ञः भूत्वा प्रजायाः पालनं करोतु। तदा न, वचनं तु वचनं भवति। तस्य वचनस्य पालनस्य निमित्तं सः वनं गतवान्। मित्राणि, अद्य अस्माकं समीपे अपि तथैव समयः आगतः अस्ति। यदि अस्मिन् समये वयम् अस्माकं पुत्राणां कृते यदि संस्कृतस्य महत्त्वं न वदिष्यामः चेत् अग्रे अमेरिका, ब्रिटेन्, रूस्, जर्मनी ततः जनाः आगत्य अस्मान् वदिष्यन्ति कि संस्कृतमेव जीवनस्य मूलम् अस्ति। तदा तु अस्माकं कृते बहु लज्जाया विषय भविष्यति। यथा योगः योगा भूत्वा आगच्छति चेत् वयम् अंगीकारं कुर्मः, आयुर्वेदा भूत्वा आगच्छति चेत् वयम् अंगीकारं कुर्मः। किं संस्कृतं संस्कृता भूत्वा आगमिष्यति चेत् अंगीकारं करिष्यामः किं? न, संस्कृतम् अस्माकं रक्ते अस्ति, प्रत्येकस्मिन् रक्तस्य कणे संस्कृतम् अस्ति। किञ्चिदेव प्रयासं करिष्यामः चेत् सा बहिः आगन्तुम् उद्युक्ता अस्ति। तस्मिन् विषये अस्माकं चिन्तनं भवेत्। मम पुत्रः रामायणं पठेत्। पश्यतु, 20-30 वर्षेभ्यः पूर्वं प्रत्येकस्मिन् परिवारे रामायणस्य पाठः भवति स्म। एकः पाठः भवतु, एक चौपाई भवतु वा, एक पेज भवतु वा, किमपि पठति स्म। अद्य आरभ्य वयं तत् कार्यं कुर्मः। तेन किं भविष्यति? संस्काराः कुतश्चित् आपणात् क्रयं कृत्वा आनेतुं न शक्नुमः। संस्काराः तु परिवारे उत्पन्नाः भवन्ति। संस्कारस्तु परिवारस्य ये ज्येष्ठाः यथा आचरणं कुर्वन्ति तदनुगुणमेव बालाः कुर्वन्ति। किं मम परिवारे मम पत्नी अहं प्रातः शीघ्रम् उत्थाय कराग्रे वस्ते लक्ष्मी वदामि किं? किम् अहं कृतज्ञतां ज्ञापयामि कि हे ईश्वरः, अद्य भवान् सम्पूर्णदिनं सम्यक् जातः, एतस्य कृते धन्यवादः। किं भोजनं कर्तुम् उपविष्टवान् अस्मि, तदा कृषकस्य कृते कृतज्ञतां ज्ञापयामि किं? किम ईश्वरस्य कृते धन्यवादं ज्ञापनं करोमि किं? किं सहना भवतु सहनो भुनक्तु सह वीर्यं कर्वावहै तेजस्विनामावस्तु। एषा मन्त्रं पठित्वा मम मनसि एतद् अहं सर्वेभ्यः एतादृशं भावं सम्पादयामि किं? किं
दीप प्रज्वलन समये दीपं ज्योति नमस्तुभ्यं हम करोमि किम् एते लघु लघु अंशानः एव अस्माकं गृहस्य बालानां कृते संस्काराः भवन्ति ते एनं सर्वं दृष्ट्वा एव अग्रे ते अस्माकं कृते या समाजस्य कृते अवधारणां स्थापयन्ति तो मित्राणि मम पिता अस्ति चेत् किं अहं तस्य चरणस्पर्शं कुर्वन् अस्मि किं मम माता अस्ति तर्हि तस्याः चरणस्पर्शं कुर्वन् अस्मि किम् एते संस्काराः सन्ति सम्पूर्ण प्रातः कालात् शयनपर्यन्तं यानि यानि कार्याणि करणीयानि भारतीय जीवन मूल्य आधारित तानि किं कुर्वन् अस्मि अहम् एतस्मिन् विषये चिन्तनस्य आवश्यकता अस्ति किम् अहं वदामि गीता अस्ति ईश्वरः अस्ति सर्वं शाश्वत अस्ति तर्हि किम् अपठित्वा एव तद् भवितुम् अर्हति किम् यावत् पर्यन्तं रसगोलकं न खादामः तावत् पर्यन्तं तस्य आस्वादनं कथं कर्तुं शक्नुमः तो मित्राणि न्यूनातिन्यूनं श्लोकद्वयमपि उच्चैः उक्त्वा बालकानां कृते श्रवणाभ्यासं कारयामः स्वस्य आचरणे आनयामः एतत् जीवनस्य परिवर्तनम् एतेनैव भविष्यति एतदेव अस्माकम् अमूल्यनिधिः अस्ति पश्यतु अस्माकं ज्येष्ठाः पूर्वजाः ऋषयः सर्वाः ये विज्ञान आधारित विषयाः आसन्ति सर्वेपि पूजनपाठतः योजितवन्तः मम मातामही न जानाति स्म कि पिप्पलवृक्षः 24 घण्टा तत्र ऑक्सीजनं ददाति न जानाति सा तुलसी बहूनां रोगाणाम् उपचारं करोति सा न जानाति किन्तु सा एतत् जानाति स्म कि पीपल रक्षणीयः पीपलस्य पूजा करणीया तुलसी गृहे भवतु एतत् सा जानाति स्म एतत् कथं जानाति एते अस्माकं पूर्वजाः योजितवन्तः अद्य विश्वः वदति गोमूत्रात् बहूनां रोगाणां निराकरणं भवति अस्माकं पूर्वजाः तो प्रत्येकस्मिन् धार्मिक अनुष्ठाने गोमूत्रस्य गोबरस्य तत्र तस्मिन् समायोजनं कृतवन्तः किन्तु 1,000 वर्षस्य यत् परतन्त्रता आसीत् मित्राणि तस्मात् कारणात् अस्माकम् एतत् पराभवः जातः इदानीं पुनः स चक्रः उत्थानस्य आगतः अस्ति अस्मिन् भारतस्य उत्थानस्य यद् आन्दोलनम् अस्ति अस्मिन् आन्दोलने मा भारती अस्माकं चयनं कृतवती अस्ति वयं सर्वेपि मिलित्वा अस्मिन् राष्ट्रयज्ञे स्वकीय आहुतिं दद्मः स्वकीय परिवारं संस्कृत परिवारं कुर्मः भारतीय मूल्य आधारित जीवनं स्वयमपि जीवामः अन्येभ्यः अपि प्रेरणां दद्मः तदेव अस्माकं जीवनस्य सार्थकता भविष्यति पुनरपि भारतस्य वैभवं वयं संस्कृत माध्यमेन आनेतुं शक्नुमः अस्माकं भारते कदापि धनं पैमाना न आसीत् समृद्धेः अस्माकं जीवने तथा न आसीत् अस्माकं पूर्वजानां कृते धनसङ्ग्रहणम् एकमेव एकसूत्रीय कार्यक्रमः न आसीत् ते तो केवल बौद्धिक सम्पदां सम्पादितुम् एव उद्युक्ताः भवन्ति स्म एतत् जीवनं किमर्थं मया प्राप्तम् अस्मिन् जीवने मया किं करणीयम् एतस्मिन् विषये एव अनुसन्धानं कुर्वन्ति स्म अस्माकमपि एकं लक्ष्यं भवेत् यदि अस्मिन् जीवने वन लाइफ वन मिशन मया अस्मिन् जीवने किं सम्पादनीयं किं करणीयम् अस्मिन् विषये चिन्तनं भवेत् इदानीं मया 1 मास 2 मास चतुर्मासेभ्यः यत् पठितं तस्य उपयोगः समाजाय कथं भवेत् तस्मिन् विषये चिन्तनं करणीयं स्वार्थी जीवनम् अस्माकं कदापि नासीत् न अस्माकं पूर्वजानाम् आसीत् न ऋषीणाम् आसीत् ते सर्वेपि परोपकाराय एव जीवन्ति स्म पश्यतु दधीचि ऋषिं पश्यतु स्वकीय अस्थिं सः राष्ट्राय दत्तवान् आसीत् पश्यतु तादृशान् बहवः जनाः सन्ति ऋषयः ये केवल राष्ट्र समाज और मानवता निमित्त एव स्वकीय जीवनं दत्तवन्तः तो अस्माकं वंशजाः तो ते सन्ति ते भोगशालिनः न आसन् ते त्यागशालिनः आसन् अद्यापि वयं कृष्णं यदि कृष्णस्य पूजां कुर्मः चेत् सः बालकृष्णः गोपालकृष्णस्य पूजां कुर्मः रामस्य पूजां कुर्मः चेत् वनवासी रामस्य पूजनं कुर्मः तो तादृशी परम्परा अस्माकम् अस्ति तां परम्पराम् अनुसृत्य अस्य राष्ट्रस्य निर्माणे वयं कथं स्वकीय जीवनस्य कश्चन अंशः समर्पयामः अस्मिन् विषये चिन्तनस्य आवश्यकता अस्ति मम पुत्रः सन्मार्गे कथं गच्छेत्
अस्मिन् विषये चिन्तनस्य आवश्यकता अस्ति। नो चेत् भवन्तः कोट्याधिक धनं स्थाप्य अपि गच्छन्ति चेत् तस्य कोऽपि लाभः नास्ति। एकः एव पुत्रः श्रेष्ठः, यः समाजस्य कृते राष्ट्रस्य कृते चिन्तनं करोति। नो चेत् वयं बहवः घटनाः इदानीं भवन्ति। मुम्बै नगरस्य एव काचित् पुरातनी घटना अस्ति। तस्याः एका वृद्धा आसीत्, तस्याः पुत्र विदेशे आसीत्। सा मृता बहुकालेभ्यः न दृष्टाः, केनचित् द्वारा उद्घटिता। तावत् अस्थिपञ्जरः एव आसीत्, अन्यत् सर्वं नष्टम् आसीत्। तादृशः समाजस्य निर्माणम् अस्माकम् उद्देशः नास्ति। मातॄन् पितॄन् सह वृद्धाश्रमं प्रेषयेत्, तादृशस्य समाजस्य कल्पना अस्माकं नास्ति। अस्माकं समाजस्य कल्पना तु रामस्य परिवारस्य तादृशी अस्ति। परस्परत्यागस्य भावः, अन्यस्य कृते केवल त्यागः, स्वनिमित्तं किमपि चिन्तनं नास्ति। तादृश परिवारस्य कल्पना करणीया। एतदर्थमेव रामायणं प्रत्येकस्मिन् गृहे अस्ति। अस्माकं भारतीय संस्कृत्याः, भारतीय समाजस्य एतदेव अमूल्यम् अस्ति, यत् सः यत्किमपि अस्ति तत् सर्वं न स्वीकरोति। यत् समाजस्य कृते, राष्ट्रस्य कृते यद् आवश्यकम् अस्ति तदेव स्वीकरोति, तस्य एव पूजां करोति। अतः अहम् अद्य भवद्भिः निमित्तम् एकमेव आग्रहं करोमि। अद्य आरभ्य भवन्तः यद् पठितवन्तः तस्य निष्ठापूर्वकं पुनरभ्यासं कुर्वन्तु, समाजे कुर्वन्तु, परिवार निमित्तं कुर्वन्तु, और पुनः रामायणस्य महत्त्वं वदतु, भगवद्गीतायाः महत्त्वं वदन्तु। अस्माकं यत् साहित्ये एका भगिनी उक्तवती आसीत् खगोलविज्ञानविषये। पश्यतु, अस्माकं खगोलविज्ञानिनः कीदृशाः आसन्। ते पूर्वमेव सर्वं रचनां कृत्वा, यथा उज्जयिनी मध्ये अहम् एक लघु वदामि। कर्करेखा गच्छति, तत्र कर्केश्वर महादेव मन्दिरम् अस्ति। कर्करेखायाः उपरि एव। न जाने कदा सहस्राधिक वर्षेभ्यः पूर्वं ते तत्र शिवलिंगं स्थाप्य जनाः तत्र पूजनं कुर्वन्ति कर्केश्वर महादेवस्य। ते कर्करेखां जानन्ति स्म अस्माकं पूर्वजाः, यत्र कर्करेखा अस्ति। अतः ते तत्र शिवलिंगं स्थाप्य समाजस्य कृते ते तत्र धर्म आधारित व्यवस्थां कृतवन्तः। तादृशः अस्माकं पूर्वजाः आसन्। 5000 वर्ष पूर्वं ते दूरदर्शनस्य आविष्कारं कृतवन्तः आसन्। यथा सञ्जयः धृतराष्ट्रस्य कृते लाइव प्रसारणं, लाइव कमेंट्री तत्र कृतवान् आसीत्, तद् विज्ञानम् आसीत्। 5000 वर्ष पूर्वं स टेस्ट ट्यूब इति बेबी एतस्य आविष्कारं भगवान् वेदव्यासः कृतवान् आसीत्। गान्धारी एतस्याः एक पिण्डमेव गर्भतः आगतः आसीत्। सः भगवान् वेदव्यासः 101 खण्डान् पृथक् कृत्वा 101 शिशूनां मध्ये परिवर्तनं कृतवान् आसीत्। तद् विज्ञानम् अस्माकम् अस्ति। अस्माकं विज्ञानं तु विमानम् अस्ति, पुष्पक विमानस्य कि ये सर्वेपि उपविशन्ति चेदपि एक स्थानं रिक्तं भवति। लक्षाधिक उपवासयन्तु तदापि एक स्थानं रिक्तम् अस्ति। तादृशं विज्ञानम् अस्माकम् अस्ति। अस्माकं तु पाराशर ऋषेः कृषितन्त्रम् आसीत्, उन्नत कृषितन्त्रं, येन समाज भारतीय जनैः विश्वस्य कृते वस्त्राणि दत्तं, भोजनं दत्तं। एषा संस्कृति भारतस्य आसीत्। तान् वयं स्मरणं कुर्मः। तेषां ग्रन्थाः, तैः ये ग्रन्थाः रचिताः तेषां पठनं वयं कुर्मः, अन्यान् पाठयामः, स्वकीय पुत्राणां कृते अध्ययनस्य व्यवस्थां कुर्मः। तदा एव अस्य राष्ट्रस्य पुनर्वैभवं भविष्यति। पुनरपि एषः विश्वे प्रप्रथम स्थानं प्राप्स्यति। और एषः समय आगतः। सर्वेपि जनाः पुनरागच्छन्ति, वदन्ति संस्कृतं सर्वश्रेष्ठ भाषा अस्ति, निश्चयेन अस्ति। अद्यतन विज्ञानं वदति संस्कृतं वदति चेत् बहुनां रोगाणां नाशः भवति। अद्य विज्ञानं वदति कृष्णः गोपालकः आसीत्, धेनोः उपयोगिता सः उक्तवान् आसीत्। अद्यतन अमेरिके जनाः वदन्ति यदि धेनुः समीपे गत्वा समययापनं कुर्मः चेत् तथा सकारात्मकता आगच्छति, नकारात्मकता दूर गच्छति, एक उत्साहः आगच्छति, ऊर्जा मिलति। एते विदेशी जनाः इदानीं वदन्ति अस्माकं पूर्वजाः सहस्रशः वर्ष पूर्वमेव उक्तवन्तः आसन् धेनुः कीदृशे समाजस्य कृते उपयोगी अस्ति। मित्राणि, अस्माभिः अस्मिन् विषये चिन्तनं करणीयं। बहु समृद्ध परंपरा अस्ति अस्माकं ज्ञान विज्ञानस्य, किन्तु पठेतारः न सन्ति।
किं स्वकीय पुत्रान् तस्मिन् विषये योजितुं शक्नुमः, स्वयं पठामः, अन्यान् प्रेरयामः, तर्हि एतत् सर्वं साधितुं शक्नुमः। अस्माकं भारते कस्यापि किमपि न्यूनता नास्ति, सर्वमपि अस्ति, किन्तु आवश्यकता अस्ति समर्पित जनानाम्, आवश्यकता अस्ति समर्पित कार्यकर्तॄणाम्। आगच्छन्तु, संस्कृत भारत्या सह योजिताः भवन्तु, तन मन धन सर्वविद अहं संस्कृताय समर्पयामि, संस्कृतस्य कृते समर्पितः भवामि। यदि धनम् अस्ति चेत् धनं ददामि, तन अस्ति तर्हि तस्य कृते समयं ददामि, यद् आवश्यकं तत् सर्वं दत्वा अहं राष्ट्रनिर्माणे स्वकीय भूमिकां निर्धारणं करोमि। मम जीवनम् अस्ति, मम जीवनस्य एकं लक्ष्यम् अस्ति, संस्कृतं लक्ष्यं मया प्राप्तम् अस्ति, संस्कृतं स्वीकृत्य राष्ट्रस्य समाजस्य सेवाम् अहं करिष्यामि। नो चेत् मित्राणि, अद्य वयं बालानां कृते पञ्चामृतस्य महत्त्वं न वदामः, तर्हि ते बिस्की रम्प पास्यन्ति चेत् अस्माकं दोषः। अद्य वयं बालानां कृते गीता रामायणस्य महत्त्वं न वदामः चेत् अग्रे गत्वा ते किमपि अश्लील साहित्यं पठिष्यति चेत् अस्माकं दोषः। वयं गीता रामायणस्य महत्त्वं न उक्तवन्तः। अद्य वयं यदि गंगा धेनोः अस्मितायाः विषये न वदिष्यामः चेत् अग्रे गत्वा सा नास्तिक भविष्यति चेत् अस्माकं दोषः। वयम् एतेषां विषये विशेषणं न उक्तवन्तः। अतः मम हस्तं योजित्वा अद्य आग्रहः अस्ति, अस्मिन् विषये चिन्तनं कुर्मः, यत् पठितवन्तः तत् सर्वमपि समाजाय प्रत्यर्पयामः। ज्ञानं दानेन वर्धनं भवति। भवन्तः इदानीं यदि पाठनम् आरम्भं करिष्यन्ति चेत् भवतां क्षमता वर्धिता भविष्यन्ति, भवन्तः संस्कृतेन सम्भाषणं कर्तुं शक्नुवन्ति। पुनः मम चेतन महोदय अन्ये ये सन्ति आयोजकाः, तेभ्यः सर्वेभ्यः एकः आग्रहः अस्ति, कृपया सप्ताहे एकवारं मेलनस्य समयः निश्चयं कुर्वन्तु, तत्र शास्त्र अध्ययनस्य व्यवस्थां कुर्वन्तु। तेन भवतां समूह प्रखरतां याति, विद्वतां यास्यति। भवन्तः सर्वेपि संस्कृतस्य सेवकाः भूत्वा कथञ्चित् संस्कृतस्य सेवायां सर्वेपि संलग्नाः भविष्यन्ति। वयं सर्वेपि मिलित्वा राष्ट्रस्य कृते यत् यत् करणीयं सर्वं करिष्यामः, तद् संस्कृतमाध्यमेन करिष्यामः। अधिकं समयः जातः, क्षम्यताम्, अहं याचयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुर्भाग् भवेत्। एषा पंक्ति संस्कृते अस्ति, भारतीय जनानां हृदये अस्ति। केवल भारतीय एव चिन्तनं कर्तुं शक्नुवन्ति, सर्वे सुखिनः भवन्तु इति। अस्य अन्यः कस्यापि संस्कृत्याम् एतादृश चिन्तनं नास्ति। अतः वयं सर्वेपि राष्ट्र विश्वस्य निमित्तं जीवनं जीवामः, सर्वेपि संस्कृतेन सम्भाषणं कुर्मः। पुनः भवद्भ्यः सर्वेभ्यः हार्दं धन्यवादं ज्ञापनं करोमि। वदतु संस्कृतं, जयतु भारतं। धन्यवादः। जय श्रीराम, जय श्रीराम।